सर्वेभ्यः होलिपर्वणः शुभाशयाः। होलिपर्वणि प्रथमतः रक्तवर्णं लेपयन्ति। रक्तवर्णः अनुरागं सूचयति। हरिद्राचूर्णस्य वर्णः पीतः। पीतवर्णः परिशुद्धतां स्वास्थ्यं च प्रकटीकरोति। हरिद्राचूर्णः प्राकृतिकपूतिरोधकः अस्ति। प्रकृत्याः वर्णः हरितः। हरितवर्णः समृद्धिं नवीनतां सूचयति। भगवान् श्रीकृष्णस्य वर्णः नीलः। अतः श्रीकृष्णं नीलमेघश्यामः इति वयं वदामः। नीलवर्णः शान्तिं लक्षयति। पाटलवर्णः आनन्दं वयस्य भावं च निर्दिश्यति। धूमलवर्णः प्रज्ञां क्षमतां च प्रकटीकरोति। नारङ्गीवर्णः त्यागं धैर्यं च वेदयति। नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।